विश्रांते नित्यं सोदरमूर्तये कुवकुव कुर्यात् सदा मङ्गलम् कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मा पातु सरस्वती भगवती कुर्यात् सदा मङ्गलम्। गंगा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कावेरी शरयू महेन्द्रतनया शरमण्वती वेदिका क्षिप्रा नेत्रवती महासुरनदी या गण्डकी पूर्णा पूर्णजले समुद्र सरिता कुर्यात् सदा मङ्गलम्। राजमणि सदा विजयते रामं रमेशं भजे रामेणाभियता निशाचरचमू रामाय तस्मै नमः। रामानास्ति परायणं परतरं रामः सदा सोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे कुर्यात् सदा मङ्गलम्। तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपश्री परिवेष्टितो विजयते कुर्यात् सदा मङ्गलम्। लक्ष्मी कौस्तुभ पारिजातकसुरा धन्वन्तरीश्चन्द्रमा गावः कामदुधा सुरेश्वर गजो रम्भानि देवाङ्गनाः अश्वः सप्तमुखो द्विषौ हरिधनु शङ्खो मृतश्चाम्बुदे रत्नानीह चतुर्दशा प्रतिदिनं कुर्यात् सदा मङ्गलम्। शुभकरा हेमादयो राजयो नक्षत्राणि संयोगकाशतितया तद्देवता सद्गणाः मासाधारकवस्त्रतैव दिवसा सन्ध्या तथा रात्रयो सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्यात् सदा